नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः चतुर्विंशतितमः श्लोकः अहमत्र पठामि। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना। अतः श्लोकस्य पदच्छेदः ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणा हुतं ब्रह्म एव तेन गन्तव्यं ब्रह्मकर्म समाधिना। अनन्तरं श्लोकस्य अस्य अन्वयः अर्पणं ब्रह्म हविः ब्रह्म ब्रह्माग्नौ ब्रह्मणा हुतं ब्रह्म ब्रह्मकर्म समाधिना तेन ब्रह्म एव गन्तव्यम्। अन्ते श्लोकस्य सारांशश्च होमकर्म ब्रह्म भवति। होमसामग्र्यः होमाग्निः होमक्रिया होता च ब्रह्म एव। कर्म ब्रह्म इति पश्यतः ब्रह्मरूपिणः यज्ञकर्तुः प्राप्यस्थानं च ब्रह्म एव भवति। धन्यवादः।